आयुरारोग्ये ऐश्वर्याणां धर्मार्थकाम्य मोक्षशतुर्विद्या बलपुरुषात् सिद्ध्यर्थस्य धर्मः पत्न्याः पतिशुश्रूपपूर्वगतिज्ञ सुमङ्गल्य सिद्ध्यर्थस्यः मम कुटुम्ब मानव मानवी गानं सरस्वती दक्षिणामूर्ति ऐग्रीव प्रसादिनि सकल विद्या पठन मानलोकन पूर्ण अभियाशु सिद्ध्यर्थं रक्षाय प्रथमशरण्यायं सिद्ध्यर्थं सङ्गीत भरतनाट्य सकलशास्त्रकला सुनन्तरविरुद्ध सिद्ध्यर्थमस्मिन् मम गृहे आदिलक्ष्मी धान्यलक्ष्मी दीर्घलक्ष्मी गजलक्ष्मी सन्तानलक्ष्मी विजयलक्ष्मी विद्या लक्ष्मी ऐश्वर्य धनलक्ष्मी इत्यादि अष्टलक्ष्मी निरन्तर निवासन सिद्ध्यर्थ कल्पक विनायक महागणपति प्रसादिनि सकल विध शङ्कर दोष निवारण अभिवृद्धि सिद्ध्यर्थस्य वल्ली देवसेना समेत सुब्रह्मण्य स्वामी अनुभूति विभूति प्रसादिनि कुटुम्ब शुभमङ्गल वैभव जयत्व सिद्ध्यर्थ मरिय धर्मशास्त्र प्रसादिनि कुटुम्ब क्षेमलाभ पुत्रलाभ सिद्ध्यर्थं पृथिवी क्षेत्रलङ्कृतो कामाक्षिकं परेश्वर स्वाहा क्षेत्रलङ्कृतो किलाण्डेश्वरि समेत जम्बुकेश्वर महावायु चित्रलङ्कृत प्रशिनाम्बिका समेत कलहस्तेश्वर स्वाहाग्नि चित्र अलङ्कृत पृथिकाम्ब समेत अरुणाचलेश्वर स्वाहागाय चित्र अलङ्कृत शिवगाम सुन्दरी समेत चिदम्बर நடராஜேஸ்வர ஸ்வஹா இத்தியாதி பஞ்சபூத क्षेत्रलङ्कृत பார்வதி பரமேஸ்வர अनुग्रहेण आशीर्वाद अभिवृद्धि सिद्धतस्यः युगजन्म पूर्वजन्म जन्म जन्मान्तरेषु बाल्यवैशुकुमारि नर्तकेषु भाभार्ष्य सम्भावित सकलविध पापदोष निवारण अभिवृद्धि सिद्धर्थ शालमेल मंगा समेत मच्चावतार कुर्म अवतार वामन अवतार नरसिंह अवतार कक्की अवतार श्रीराम कृष्ण अवतार परशुराम दशविध अवतार स्वरूप श्री वेंकटाचलपति प्रसाद रंगनाथेश्वर स्वामी कृपाकटाक्षर आशीर्वाद अभिवृद्धि सिद्धर्तस्यः अणिमा सिद्धि लघिमा सिद्धि प्राप्ति सिद्धि प्रकाम्य सिद्धि इष्टव सिद्धि वशिष्ठ सिद्धि अष्ट सिद्धि देवदानम अष्टविध ऐश्वर्य अभिवृद्धि सिद्धर सरस्वती ब्रह्म प्रसादेन सद्बुद्धि सद्मङ्गल सद्विद्यानुग्रहेण कृपाकटाक्षराशीर्वाद अभिवृद्धि सिद्ध्यर्थ वास्तु ब्रह्म वास्तु पुरुष प्रसादेन लोके नगर आलय आश्रम सकल वास्तु दोष निवारण अभिवृद्धि सिद्ध्यर्थस्य सर्पदोष निवारण अभिवृद्धि सिद्ध कालदोष निवारण अभिवृद्धि सिद्ध राहु केतु गृह दोष निवारण अभिवृद्धि सिद्ध्यर्थस्य मम कुटुम्ब सकल विध अधिशिख्र विभाग अभिवृद्धि सिद्ध्यर्थस्य महाश्री कुबेलमूर्त समेत श्री वल्लीदेव समेत श्री सुब्रह्मण्य स्वामी कृपाकटाक्षराशीर्वाद अभिवृद्धि सिद्ध्यर्थस्य ओम स्किन्धाय नमः गुहनाय नमः षण्मुखाय नमः फालनेत्र प्रभुवे नमः प्रभुवे नमः पिङ्गलाय नमः कृतिकासुनाय नमः शुकीभागनाय नमः दुष्टदूतभयङ्कराय नमः शक्तिध्राय नमः तारकासुरसंहाराय नमः कुमाराय नमः मद्याय नमः प्रमद्याय नमः नमः शूरसेन सेनाधिपतये नमः देवसुतनाय प्रज्ञानाय नमः कृपालवाय नमः भक्तवत्सलप्रदाय नमः सुतनप्रदाय नमः शिवस्वामिन्य नमः गणस्वामिन्य नमः सर्वात्नाय नमः अनन्तशक्तिन्य नमः अनन्तशक्तिन्य नमः गहनाय नमः अहनाय नमः एकवर्णाय नमः त्रिवर्णाय नमः चतुर्वर्णाय नमः पञ्चवर्णाय नमः चतुर्भुजाय नमः प्रधापतिप्रधाय नमः हराय नमः हरवल्लभप्रधाय नमः अग्निगर्भाय नमः अमिगर्भाय नमः सर्वगर्भाय नमः सर्वनेत्रप्रदाय नमः तपस्पतिन्य नमः वासुवाय नमः विडिवेशवाय भुजिताय नमः कहनाय नमः श्रवणाय नमः मन्त्रप्रदाय नमः महामन्त्राय नमः मायद्राय नमः महामाय्याय नमः वेदगर्भाय नमः रोगनाशनवर्णप्रदाय नमः अनन्तशक्तिन्य नमः अहनाय नमः डम्भाय नमः नित्वराय नमः प्रकृतये नमः गुहनाय नमः वंशवत्तप्रदाय नमः देवसुतनाय नमः मयूरभागनप्रदाय नमः सुब्रह्मण्याय कडम्भाय कडम्बमूर्तियाय नमः सर्वमूर्तप्रदाय सर्वबालकप्रदाय नमः भक्तवत्सलप्रदाय नमः कल्याणगुरुप्रदाय नमः अनन्ताय नमः धर्माय नमः ज्ञानाय नमः वैराग्याय नमः पद्मनाभाय नमः अनन्तनाय मूर्तिभ्यो नमो नमः सर्वदेवतमूर्तिभ्यो नमो नमः। नमस्तेस्तु गणपति तुभ्येवं प्रत्यक्षं दद्धासि तुभ्येकलेवं वर्धासि तुभ्येकलेवं दद्धासि मेवं सर्वं कल्पितं ब्रह्मासि तुं साक्षात् आत्मासि नित्यं मृदं भस्मिं सत्यं भस्मिं अभद्भारम् अभबाधारम् अभनूषाणवशिष्याणम् अवोध्रात्तादवजोत्तादवभात्तादे सर्वदूमां भागी भागी समन्तातुं ब्रह्मयस्तं जिम्ममयः तुं ब्रह्ममयः तुं सत्यानन्दाविधियोऽसि तुं ज्ञानमयो विज्ञानमयो श्री तुं सर्वं जगत्तद्दिष्टिते तुं सर्वमुच्चयति तुं भूमिधापो निलो निलो रवः तुं दत्त्वाधरारे तुं भागपतेन तुं गणत्रियादिधक तुं ध्येयत्रियादिधक तुं मूलाधारे श्रुतियो शन्त्यं तुं शक्तित्रियादीनवः तुं योगिनो त्रियोदि नित्यं तुं ब्रह्मस्तं विष्णुस्तं रुद्रस्तं इन्द्रस्तं। अग्निहस्तं वायुवस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्म गुरुबृहस्पति श्रीमन्महाश्री कार्तिकेय मूर्तिभ्यो नमः। कार्तिकेयाय पद्महे षष्ठिहस्ताय देवेः तन्नो स्कन्दगुरुदेवतमूर्तिभ्यो नमो नमः। योपं पुष्पं वेद विषमाण विषमाण चन्द्रमा पुष्पं विषमाण विषमाण भवति। एवं वेद यो भायद्रं वेद आयद्रवान् भवति। वेदोत्तर मंत्र पुष्प सर्पशत्रं समर्पयामि सर्पाञ्जलिं दृश्यामि। नानाविध वेदोत्तर परिमल मंत्र पुष्पं मुहर्पयामि स्थापयामि स्थानं समर्पयामि। श्रीमन्महाश्री कुबेर देवतमूर्त आवाहनं दर्शयामि। सर्वं करिष्याः।